ओम सफला सन्तु यजमानस्य कामाः। ओम शुभं भवतु। ओम कल्याणमस्तु। ओम सौभाग्यमस्तु। ओम सौभाग्यमस्तु। ओम शुभं भवतु। ओम कल्याणमस्तु। ओम स्वस्ति। ओम स्वस्ति। ओम स्वस्ति। ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनु निर्व्यसेमहि देवहितं यदायुः तत्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदशतं जीवेम शरदशतं शृणुयाम शरदशतं प्रब्रवाम शरदशतमदीनस्याम शरदशतं भूयश्च शरदशतम्